अथ 37 सर्गः। तच्छ्रुत्वा राक्षसेन्द्रस्य वाक्यम् वाक्यविशारदः प्रत्युवाच महातेजा मारीचो राक्षसेश्वरम्। सुलभाः पुरुषा राजन् सततम् प्रियवादिनः, अप्रियस्य च पथ्यस्य वक्ता श्रोता च दुर्लभः। न नूनम् बुध्यसे रामम् महावीर्यगुणोन्नतम्, अयुक्तचारश्च पलो महेन्द्रवरुणोपमम्। अपि स्वस्ति भवेत्तात सर्वेषामपि रक्षसा, अपि रामो न सङ्क्रुद्धः कुर्याल्लोकान् राक्षसान्। अपि ते जीवितान्ताय नोत्पन्ना जनकात्मजा, अपि सीतानिमित्तम् च न भवेद्व्यसनम् महत्। अपि त्वामीश्वरम् प्राप्य कामवृत्तम् निरङ्कुशम्, न विनश्येत्पुरी लङ्का त्वया सहस राक्षसा। त्वद्विदः कामवृत्तो हि दुःशीलः पापमन्त्रितः, आत्मानम् स्वजनम् राष्ट्रम् स राजा हन्ति दुर्मतिः। न च पित्रा परित्यक्तो नामर्यादः कथञ्चन, न लुब्धो न च दुःशीलो न च क्षत्रियपांसनः, न च धर्मगुणैर्हीनः कौसल्यानन्दवर्धनः, न च तीक्ष्णो हि भूतानाम् सर्वभूतहिते रतः। वञ्चितम् पितरम् दृष्ट्वा कैकेय्या सत्यवादिनम्, करिष्यामीति धर्मात्मा दतः प्रव्रजितो वनम्। कैकेय्याः प्रियकामार्थम् पितुर्दशरथस्य च, हित्वा राज्यम् च भोगांश्च प्रविष्टो दण्डकावनम्। न रामः कर्कशस्तात नाविद्वान्नाजितेन्द्रियः, अनृतम् न श्रुतम् चैव नैव त्वम् वक्तुमर्हसि। रामो विग्रहवान् धर्मः साधुः सत्यपराक्रमः, राजा सर्वस्य लोकस्य देवानामिव वासवः। कथम् नु तस्य वैदेहीम् रक्षिताम् स्वेन तेजसा, इच्छसे प्रसभम् हर्तुम् प्रभामिव विवस्वतः। शरार्चिषमनाधृश्यम् चापखड्गेन्धनम् रणे, रामाग्निम् सहसा दीप्तम् न प्रवेष्टुम् त्वमर्हसि। धनुर्व्यादितदीप्तास्यम् शरार्चिषममर्षणम्, चापबाणधरम् तीक्ष्णम् शत्रुसेनापहारिणम्। राज्यम् सुखम् च सन्त्यज्य जीवितम् चेष्टमात्मनः, नात्यासादयितुम् तात रामान्तकमिहार्हसि। अप्रमेयम् हि तत्तेजो यस्य सा जनकात्मजा, न त्वम् समर्थस्ताम् हर्तुम् रामचापाश्रयाम् वने। तस्य वै नरसिंहस्य सिंहो रस्कस्य भामिनी, प्राणेभ्योऽपि प्रियतरा भार्या नित्यमनुव्रता। न सा दर्शयितुम् शक्या मैथिल्योजस्विनः प्रिया, दीप्तस्येव हुताशस्य शिखा सीता सुमध्यमा। किमुद्यमम् व्यर्थमिमम् कृत्वा ते राक्षसाधिप, दुष्टश्चेत्त्वम् रणे तेन तदन्तमुपजीवितम्। जीवितम् च सुखम् चैव राज्यम् चैव सुदुर्लभम्, यदीच्छसि चिरम् भोक्तुम् मा कृथा रामविप्रियम्। स सर्वैः सचिवैः सार्धम् विभीषणपुरस्कृतैः, मन्त्रयित्वा स धर्मिष्ठैः कृत्वा निश्चयमात्मनः। दोषाणाम् च गुणानाम् च सम्प्रधार्य बलाबलम्, आत्मनश्च बलम् ज्ञात्वा राघवस्य च तत्त्वतः। हितम् हितवनिश्चित्य क्षमम् त्वम् कर्तुमर्हसि, अहम् तु मन्ये तव न क्षमम् रणे समागमम् कोसलराजसूनुना। इदम् हि भूयः शृणु वाक्यमुत्तमम् क्षमम् च युक्तम् च निशाचराधिप। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 37 सर्गः।